आरम्भं करोतु। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः महोदय। धन्यवादः महोदय। अस्तु, वयं गतसप्ताहे अलङ्कारस्य विषये किञ्चित् ज्ञानं प्राप्तवन्तः। अलङ्कारः नाम किम्? अनेन अलङ्क्रियते हा, गद्यं वा पद्यं वा हम्म, अनेन अलङ्क्रियते तत् अलङ्कारः। हा, यः पद्यं यः वा गद्यं वा तम् अलङ्कारं करोति, सः अलङ्कारः। उत्तमम्। अलङ्कारस्य प्रभेदाः के? द्विधा हम्म, प्रभेदाः स्तः। शब्दालङ्कारः, अर्थालङ्कारः। शब्दालङ्कारस्य विषये प्रसङ्गे कस्य प्राधान्यमस्ति? अ, अ, व्यञ्जनस्य प्राधान्यमस्ति महोदय। शब्दस्य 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 हा, शब्दस्य प्राधान्यमस्ति। अर्थालङ्कारे वयं न दृष्टवन्तः, परन्तु अर्थालङ्कारे तु आ, वयं शब्दं न पश्यामः, तस्य अर्थं किमस्ति तस्य प्राधान्यमस्ति। शब्दालङ्कारे तु केवलं शब्दं प्राधान्यम् अस्ति, शब्दस्य प्राधान्यमस्ति। तत्र वयं आम्, आम्, शब्दस्य किं दृष्टवन्तः, किं भवति, यावत्पर्यन्तं वयं दृष्टवन्तः? शब्दालङ्कारे अ, द्वे द्वौ भेदौ हा, स्तः। सत्यं। अ, तत्र अ, किं विषयं, शब्दस्य किं विशेषणं वयं दृष्टवन्तः, किं भवति? व्यञ्जनं व्यञ्जनमेव। व्यञ्जनं व्यञ्जनस्य समूहः सन्ति चेत् हा, तस्य किं अ, भवति? चेकानुप्रासः भवति। चेकानप्र न न न न न। I don't know. पुनः पृच्छामि। व्यञ्जनमस्ति अथवा व्यञ्जनसमुदायमस्ति। आं महोदय। शब्दालङ्कारे तस्य व्यञ्जनस्य वा व्यञ्जनसमुदायस्य वा किं भवति आम्, दृश्यते? आ, वीप्सार्थे हा, आवृत्तिः। पुनरा हा, आवृत्तिः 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 भवति। दृश्यते। हा, आवृत्तिः भवति। हा, केवलम् आवृत्तिः एव अलङ्कारः न, अन्य प्रकार अलङ्काराः अपि सन्ति, परन्तु अस्माकं कृते केवलम् आवृत्तिः एव अस्ति पाठ्यक्रमे। So it's not just repetition. There will be rhyming, there will be other types of padaprayoga that will give beauty to the shloka. अस्माकं स्तरे तु उच्चारणसौ केवलम् आवृत्तिः एव अस्ति। वदतु रुक्मिणी महोदय। उच्चारणसौन्दर्यम् इति हा, वक्तुं कुर्मः वा?
Ucharana or not Ucharana Saundaryam, but when you listen, शब्द सौंदर्यम. Sabda, yeah. Anyway. अस्तु रुक्मिणी महोदय, शब्दालङ्कारस्य प्रभेदाः के? द्वे शब्दालङ्कारः द्विविधा अस्ति. यदि व्यञ्जन वा द्विवारम् उच्यते, not चेकानुप्रासः, अनुप्रासः अस्ति, अनन्तरं यमकम् अस्ति. यमकं पुनः अनुप्रासस्य प्रभेदद्वयमस्ति. किम्? अनुप्रासस्य प्रभेदद्वयम् सुधा महोदय. यमक चेकानुप्रासः वृत्त्यनुप्रासः. चेकानुप्रासः वृत्त्यनुप्रासः. चेकानुप्रासे किं भवति, वृत्त्यनुप्रासे किं भवति? अहं वदामि वा? वदतु वदतु. चेकानुप्रासे व्यञ्जनसमुदायस्य द्विवारं श्रूयते. द्विवारम्, एकवारं. If I say एकवारं, only once, महोदय. आवृत्तिः एकवारं, आवृत्तिः एकवारम्. आं महोदय, आवृत्तिः एकवारं. व्यञ्जनसमुदायं द्विवारं दृश्यते. The same thing is repeated once, so therefore it will appear twice. आं महोदय. किन्तु वृत्त्यनुप्रासे व्यञ्जनसमुदायं, यदि व्यञ्जनसमुदायं अनेकवारम् आवृत्तिः भवति चेत् वृत्त्यनुप्रासः भवति. एकमेव व्यञ्जनम् अपि अनेकवारं पाठयितुं शक्यते, तदपि वृत्त्यनुप्रासः. वृत्त्यनुप्रासः. सत्यं. रुक्मिणी महोदय, यमकं नाम किम्? एकं व्यञ्जनसमुदायस्य बहुवारं वृत्त्यनुप्रासः. यमक इति अर्थालङ्कारप्रभेदः वा महोदय? न, शब्दालङ्कारः एव. शब्दालङ्कारः एव. एकवारं पुनः पठतु, गृहकार्यमपि करोतु. महोदय. सुधा महोदय, भवती स्मरति वा? आं महोदय. यमकालङ्कारे पदमेव आवृत्तिः भवति, किन्तु पदस्य अर्थं भिन्नः भवति. सत्यं सत्यं. यथा छेकानुप्रासे वा वृत्त्यनुप्रासे वा शब्दस्य आवृत्तिः भवति, परन्तु यमके तु शब्दाः श्रोतुं समानं भासते, परन्तु अर्थाः तु भिन्नाः. उत्तमम्. अग्रे पश्यामः. यथा वयं दृष्टवन्तः, अलङ्कारस्य शब्दालङ्कारः अर्थालङ्कारः इति प्रभेदद्वयमस्ति. शब्दालङ्कारे पुनः अनुप्रासः यमकम् इति प्रभेदे स्तः. पुनः अनुप्रासे चैकानुप्रासः वृत्त्यनुप्रासः अस्ति. अद्य वयम् अर्थालङ्कारस्य किञ्चित् ज्ञानं प्राप्तुं प्रयत्नं कुर्मः. अर्थालङ्कारस्य अपि पञ्चप्रभेदाः सन्ति. उपमा, रूपकं,
श्लेषः अर्थान्तरन्यासः अतिशयोक्तिः। प्रथमम् उपमा किम् इति पश्यामः। तस्मात् पूर्वं यथा वयम् उक्तवन्तः शब्दालङ्कारे तु शब्दस्य प्राधान्यमस्ति, अर्थालङ्कारे तु अर्थस्य प्राधान्यमस्ति। अत्र वयम् आवृत्तिः अस्ति वा किमपि अन्यम् अस्ति वा एतत् न पश्यामः, अन्यलक्षणं पश्यामः। रुक्मिणी महोदय कृपया पठतु। अर्थालङ्कारः उपमा लक्षणम् उपमा यत्र सादृश्यलक्ष्मीः उल्लसति द्वयोः उललसति उललसति उपमा यत्र सादृश्यलक्ष्मीः उललसति द्वयोः। वेरी अत्र नैस्। पदानाम् अर्थः अपि दीयते। सादृश्यं सदृशस्य भावः लक्ष्मीः सम्पत् उललसति भवति द्वयोः उपमान उपमेययोः। नाम किम्? वर्ण्यमानस्य पदार्थस्य अन्येन पदार्थेन सादृश्यवर्णनम् उपमा। अर्थः कः? अर्थः एकं पदमस्ति, कविः अन्यत्र पदम् उपयोगं कृत्वा प्रथमपदस्य वर्णनं करोति। उत्तमम् उत्तमम्। अत्र उदाहरणम् अस्ति। मुखं चन्द्रः इव सुन्दरम्। अत्र कस्य तोलनम् अस्ति अथवा कस्य वर्णनं क्रियते? मुखस्य वर्णनं क्रियते। केन तुलना क्रियते? चन्द्रस्य तुलना। चन्द्रेण सह तुलना क्रियते। किं लक्षणं तुलना क्रियते? सुन्दरस्य भावः, सौन्दर्यं। सौन्दर्यम् इति तुलना क्रियते। मुखस्य सौन्दर्यं चन्द्रस्य सौन्दर्यं द्वयोर्मध्ये कः सम्बन्धः अस्ति? सादृश्यभावः अस्ति। सादृश्यभावम् अस्ति। तत् केन सूच्यते? इव इति पदेन उच्यते। इव इति पदेन सूच्यते। मुखमस्ति, चन्द्रः अस्ति, द्वयोर्मध्ये कः सम्बन्धः? सौन्दर्यम् इति कविः वक्तुमिच्छति। मुखस्य सौन्दर्यं चन्द्रस्य सौन्दर्यम् इव अस्ति इति कवेः आशंका। अतः किं दृश्यते अत्र? उपमायाः 4 अङ्गानि सन्ति इति वक्तुं शक्नुमः। इतः पूर्वमपि वयं दृष्टवन्तः एतत्। स्मरन्ति वा न वा अहं न जानामि, परन्तु एकवारं दृष्टवन्तः वयं। उपमा पठामि महोदय? पठतु कृपया। उपमायाः 4 अङ्गानि। उपमेयः वर्ण्यमानं वस्तु मुखम्, उपमानं येन सह तुलना क्रियते चन्द्रः, साधारणधर्मः समानगुणः सौन्दर्यम्, उपमावाचकं सादृश्यबोधकः शब्दः इव इति। अवगतम्? अवगतं महोदय। सर्वैः अवगतं वा? अस्तु, सुलभमेव। अभ्यासं कुर्मः। सुधा महोदय प्रयत्नं करोतु।
कृष्णः मेघवत् श्यामः श्यामः इत्युक्ते किम्? श्यामः डार्क् कलर् श्यामवर्णः. श्यामः मेघः इस् आल्सो अस्य क्षम्यतां, वदतु. मेघवत् श्यामः मेघः श्यामः अस्ति कृष्णः अपि श्यामः अस्ति सो कृष्णः उपमेयः उपमानं मेघः वत् साधारणधर्म श्यामः is the four angani उपमा उपमानं न साधारणधर्मः इति श्यामत्व, द डार्क्नेस्. आं महोदय. उपमावाचकम् इति वत्. श्यामलत्वं श्यामत्वं द्वौ अपि साधु एव. रुक्मिणी महोदय, अच्छा, द्वयम् अभ्यासद्वयं करोतु. अभिमन्युः अपि शूरः यथा अर्जुनः. यथा अर्जुनः शूरः अभिमन्युः अपि. ओके, अभिमन्युः is उपमेयः. अर्जुनः उपमानं. यथा साधारणधर्मः. शूरः is यथा उपमावाचकं. शूरः साधारणधर्मः. शूरत्वं द्वौ अपि शूरौ स्तः. सत्यं. शौर्यं साधारणधर्मः एवम् उच्यते. श्यामलत्वं, शौर्यं, शूरत्वम्. एतत् पदं कीदृशं पदम् अस्ति? एतानि पदानि भावः भावः एव, परन्तु तस्य नाम अपि अस्ति किल? तद्धितान्तः. उत्तमम्. भावार्थक तद्धितः. तत्र रूपत्रयमस्ति. शौर्यं, शूरत्वं, तृतीयं किम्? शौर्यं, शूरत्वं, शूरता. You can write any three for साधारण धर्म. So साधारण धर्मः यदा लेखनीयं तद्धितम् उपयुज्य लिखतु. भावार्थक तद्धितम् उपयुज्य लिखतु. राजश्री महोदय, भवती प्रयत्नं करोति वा? प्रश्नः अस्ति वा तत्र? नमस्ते महोदय. वदतु. श्रीरामः वीर्ये विष्णुना सदृशः. श्रीरामः वीर्ये विष्णुना सदृशः. उपमानं विष्णुः. उपमेयं श्रीरामः. साधारणधर्मः वीर्यं, वीरत्वं, वीरता. सदृशः उपमावाचक शब्दः. उत्तमम्. अत्र उपमेयं न उपमेयः पुल्लिङ्गशब्दम् अस्ति. अस्तु. चतुर्थमपि करोतु. माता धरित्र्या तुल्यक्षमा. माता धरित्र्या. धरित्री इत्युक्ते किम्? I think भूमिः. भूमिः. धरित्र्या.
तृतीया विभक्ति। माता उपमेयः धरित्रिः धरित्री। धरित्री धरित्री विसर्गः अस्ति वा तत्र? न न न न धरि न अहमपि सम्यक् न जानामि। धरित्र्या मीन्स् धरि नद्या नदी धरित्री इत्येव भवति इति मन्ये। परन्तु लक्ष्मी इत्यपि अस्ति किल, लक्ष्मीः। ओ, विसर्गः नास्ति, धरित्री एव। धरित्री माता उपमेयः धरित्री उपमानं तुल्यं तुल्य उपमावाचकं साधारणधर्मः क्षमा क्षमा एव अत्र, क्षमा गुणं, क्षमा भावः, क्षमा। अत्र तस्य प्रायः तद्धितरूपं न, अहमपि न जानामि। क्षाम्यम् इति अस्ति वा महोदय? क्षाम्यम् अस्ति वा? न जानामि, अहं पृच्छामि। क्षमता क्षमता क्षम्यता क्षम्यता अपि क्षम्य अस्ति, क्षम्यता क्षमता क्षमता अस्ति। क्षमता, ओके, क्षमति क्षमति मा क्षमता तस्य अर्थः भिन्नः। क्षमस्य भावः। क्षमस्य भावः व्युत्पत्तिः। कन्नडभाषायां किम् अस्ति अत्र अर्थः? योग्यते अर्हते। योग्यता, अर्हता, अर्हता, क्षमता। So this is a different meaning. अहं प्रयत्नं कृतवान्, मम अपि न ज्ञानमस्ति। क्षमा इति एव स्वीकुर्मः इदानीं। सौम्या महोदयायाः उदाहरणमस्ति, सा अपि क्षमा एव लिखितवती। अस्तु रुक्मिणी महोदय, अभ्यासद्वयं करोतु। कुसुम समान मृदुत्वं सज्जनानां हृदयम्। So सज्जनानां हृदय, नो सज्जनानां हृदयः उपमेयः कुसुमं उपमानं मृदुत्वम् इति साधारणधर्मः, समान इति उपमावाचकशब्दः। समानम् इति उपमावाचकम्। उत्तमम्। सो महोदय, तत्र भिन्नभिन्नविभक्तयः उपयुज्यन्ते। वाक्य, how it is constructed, the I mean different ways of expressing that. सत्यं सत्यम्। एकम् अन्यमपि विषयमस्ति। अत्र पश्यन्तु, उपमेयस्य उपमानस्य लिङ्गं किम्? भिन्नभिन्नलिङ्गं। मुखम् अति नपुंसकलिङ्गे अस्ति, चन्द्रः इति पुल्लिङ्गे अस्ति। द्वयोः एकमेव लिङ्गं भवेत् इति न अस्ति।
Mhm. अत्र तु अस्ति कृष्णः मेघः पुल्लिङ्गे अस्ति अभिमन्युः अर्जुनः माता धरित्री अपि तत्र लिङ्गस्य समानत्वम् अस्ति परन्तु एवमेव भवेत् इति न मृदुत्वं समान. But हृदयं कुसुमं, oh no, हृदयः, okay, अस्तु, yes. Mm. Huh. अग्रे अहं करोमि महोदय. भवती एव करोतु ओके. हनुमान् पक्वफलम् इव रक्तं सूर्यं ददर्श. हनुमान् सूर्यः उपमेयं पक्वफलं पक्वफलम् और फलम् उपमानं रक्तम् इति साधारणधर्मः. रक्तस्य भावः न जानामि. इव इति उपमावाचकशब्दः. अत्र रक्तम् इत्युक्ते ओ रक्तत्वं वर्णः. वर्णः रेड् कलर्ड् इत्यर्थः अग्रे राजश्री महोदय कृपया पठतु पूर्णोपमा लुप्तोपमा च उपमायाः अपि किञ्चित् प्रभेदरूपेण अस्ति प्रभेदः न परन्तु किञ्चित् भिन्नत्वम् अस्ति पश्यामः पूर्णोपमा यत्र उपमायाः सर्वाणि अङ्गानि उच्यते तत्र पूर्णोपमा उदाहरणं मुखं चन्द्रः इव सुन्दरम् तत्र सर्वाणि अङ्गानि सन्ति लुप्तोपमा यत्र उपमायाः किञ्चित् अङ्गं व्यक्तं न उच्यते तत्र लुप्तोपमा अङ्गं व्यक्तम् अस्ति अङ्गम् अस्ति इम्प्लैड् अस्ति परन्तु न उच्यते सो आल् फोर् विल् बि देर् बट् one or more are not spoken out or they don't appear in the vakya तत्र लुप्तोपमा इति उच्यते अवगतम् आं महोदय उदाहरणं कुम्भकर्णः तालवृक्षः इव आसीत् अत्र वदतु अङ्गानि कानि इति उपमेयः कुम्भकर्णः उपमानं तालवृक्षः इव उपमावाचकशब्दं तालवृक्षः औन्नत्यम् औन्नत्यम् इति वयं जानीमः व्यक्तमस्ति परन्तु नोच्यते अत्र अतः साधारणधर्मः नास्ति अतः एतत् उदाहरणं लुप्तोपमायाः उदाहरणम् अस्ति so one or more components of the upama of the four components one or more if they are missing they are implied but they are missing in the vakya explicitly not mentioned that is called luptopama एतत् अपि वदतु उदाहरणम् अहो कर्णसदृशः दानशीलः कर्णसदृशः अहो कर्णसदृशः दानशीलः कर्णः इति उपमानं सदृशः उपमावाचकं दानशीलत्वं साधारणगुणं किन्तु उपमेयः न उच्यते न लिखितम् अस्ति कस्य विषये वयं वदामः इति न अस्ति अत्र so we are talking about somebody whose danashilata is similar to Karna's danashilata अत्र उपमेयः न दृश्यते
अतः एतदपि लुप्तोपमायाः उदाहरणम् अस्ति. So it need not be that only sadharana dharma should be missing. It can be any of the four components. Avagatam? आं महोदय। महोदय, एकः प्रश्नः नो यमकः इत्युक्ते भिन्न अर्थः तत्तु सेतु अर्थालङ्कार शब्दालङ्कारयोः सेतुः एव अहं दृश्यते अहं पश्यामि। पुनः पुनः यमकः इत्युक्ते अर्थः भिन्नः। सत्यम्. शब्दालङ्कारः ततः अहं शब्दालङ्कार अर्थालङ्कारयोः सेतुः इति अहं पश्यामि। तत एव भ्रमः अस्ति, परन्तु नौ ऐ एम् क्लियर्। अस्तु, अभ्यासान् कुर्मः। सुधा महोदय, अत्र लुप्तोपमायाः उदाहरणानि दीयन्ते। किम् अङ्गं न अस्ति इति वदतु। तस्याः नेत्रे कमलदलसदृशे तस्याः नेत्रे, सो नेत्रे उपमेयः कमलदलम् इस् द उपमानं, सदृश उपमावाचकं तस्याः. So we have upamanam, upameyam, upameyah, upamanam, and sadharana dharma. Not sadharana dharma. Kamala dala sadrushe. No. Kamala dala laga undi. Kamala dala is the upamanam. Sadrusha is the upama vachakam. Netre is upameyaha. So what is missing here? Sadharana dharma is missing. Sadharana dharma is missing. प्रायः किं भवेत् साधारणधर्मः? कमलदल सदृशे विशालता, वैशाल्यं, सुन्दरता, किमपि। राजश्री। शार्दूल यदि सा दृष्टा प्रिया चन्द्रनिभानना मैथिली मम विश्रब्धं कथयस्व न ते भयम्। एतत् रामायणात् स्वीकृतमस्ति, अरण्यकाण्डात्। यदा रामः लक्ष्मणः सीतायाः अन्वेषणं कुर्वन्ति, तस्मिन् समये एकं शार्दूलं रामः पश्यति। तम् उद्दिश्य रामः वदति, हे शार्दूल, यदि मम पत्नीं भवान् दृष्टवान् चेत् सूचयतु, सा कुत्र अस्ति इति। कोऽपि अरण्यकाण्डं पठितवती वा? नो चेत् दीर्घरूपेण दीर्घरूपेण कथां श्रुतवती वा? न महोदय। प्रयत्नं करोतु। बहुवारं नेत्रे अश्रुः आगच्छति। बहु सुन्दरमस्ति। रामस्य विरहं कीदृशमस्ति इति वाल्मीक्या
बहु सुन्दररूपेण वर्ण्यते। सो शार्ट्कट् अपि अस्ति तेलुगु जनानां कृते। सुधा महोदय चागण्टि, यु नो अबौट् चागण्टि कोटेश्वरगर्, रैट्? तस्य सम्पूर्ण रामायणम् अस्ति. He took each kanda and he went into great depth. Even listening to that, he picked a few shlokas. The way he describes, oh, you feel like crying. Try. He's too good at it, Mahodaya. He's पर par excella. शृणोतु यदा यदि तेलुगुभाषा जानन्ति चेत् सर्वेषां कृते अस्ति। नो चेत् रामायणमेव पठन्तु। Usually, वाल्मीकिरामायणं। Mahodaya, only the Sundarakanda discourse in Tamil, usually they do Sundarakanda discourse, Sundarakanda Parayana. That's what normally we do. सत्यं Popularly. सत्यं सत्यम्। एतत् पारायणं नास्ति, एतत्तु Atha. कथापि न, प्रवचनं Pravachanam. प्रवचनमस्ति। एकः प्रसिद्धः व्यक्तिः अस्ति चागण्टि। Am Mahodaya, aham Shrutavati. श्रुतवती वा? तेलुगुभाषा I जानाति वा have भवती? न तेलुगु अहं अवगन्तुं न शक्नोमि, परन्तु चागण्ट्याः विषये अहं श्रुतवती कि ते बहु उत्तमरूपेण सत्यं। ददाति इति। अस्तु। शार्दूल यदि सा दृष्टा प्रिया चन्द्र। हे शार्दूल शार्दूल, यदि सा मैथिली मम मैथिली सा मम मैथिली मम सा मैथिली मम सा मम प्रिया चन्द्रनिभानना मैथिली दृष्टा कथस्व। भयं विना कथस्व। अत्र प्रायः क्लू मया दातव्यं। प्रिया चन्द्रनिभानन, एतत् स्वीकृत्य प्रयत्नं करोतु। उपमेयः मैथिली, प्रिया मैथिली। प्रिया मैथिली। उपमानं चन्द्रः। उपमावाचकं निभा। निभा इत्युक्ते सदृश इति मन्ये। सत्यं। निभ सदृश। आनना आनना साधारण तस्य मुखं चन्द्रस्य मुखमिव अस्ति, परन्तु कः विशेषणं चन्द्रस्य विशेषणत्वेन तुल्यते? whiteness or परन्तु अत्र अस्ति वा? न। अतः किं नोच्यते अत्र? लुप्तो तस्य साधारणधर्मः नास्ति। उत्तमम्। उपमेयः आननं, मैथिल्याः आननं, प्रियायाः आननम् अस्ति। उपमानं चन्द्रः, साधारणधर्मः नास्ति। उपमावाचकं निभ। निभ इत्युक्ते सदृशं। तस्याः मुखं चन्द्रः इव अस्ति, परन्तु कः लक्षणम् अस्ति? सुन्दरता वा किमपि अन्यं वा नोच्यते अत्र। अतः साधारणधर्मः नास्ति, अतः लुप्तोपमा। आनना इति उपमेयः। अहं मैथिली इति मैथिल्याः आननम्। Face is being compared to Chandra, not Maithili herself. अवगतं वा? आम् महोदय। सुन्दरश्लोकम् अस्ति। तस्य दैन्यं पश्यतु, रामस्य दैन्यं पश्यतु। शार्दूलमपि गत्वा पृच्छति।
तत्र जटायुः तस्य मरणमपि बहु हृदयविदारकमस्ति। हम्म। रुक्मिणी महोदय। रुक्मिणी महोदय अस्ति वा? अस्तु, सुधा महोदय। वदतु। महोदय वदतु। कैलासगौरं वृषभारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोधरं नाम निकुम्भमित्रम्। ओ तत्र दिस् रघुवंशे अस्ति। एतत् पदम् एकवारं पुनः पठतु। वृषमारुरुक्षोः वृषभा न वृषमारुक्षोः। वृषम् आरुरुक्षोः। ओके। अत्र अन्वयमपि दीयते मया सुलभार्थं सौलभ्यार्थम्। कैलासगौरं वृषम् आरुरुक्षोः अष्टमूर्तेः पादार्पणानुग्रहपूतपृष्ठं किङ्करं निकुम्भमित्रं कुम्भोदरं नाम माम् अवेहि। ओ स्मरति वा श्लोकम्? स्मरामि कैलास कैलासगौरं कैलास इति कैलास प्रथमपदस्य उपमानम् अत्र पदत्रयमस्ति। कैलासगौरं वृषं, तत्र उपमा अस्ति। अस्ति। कैलासः इति उपमानं, वृषः इति उपमेयं, श्वेतवर्णः गौरत्वम् इति साधारणधर्मः। उपमावाचकशब्दः नास्ति, तदपि लुप्तो। उत्तमम्। उपमेयः वृषः अस्ति, अत्र नन्दिनी इति तस्मिन् प्रसङ्गे। उपमानं कैलासः, साधारणधर्मः गौरत्वम्, उपमावाचकं तु नास्ति। परीक्षायाम् एतदपि लेखितव्यम्। अन्वयरचनां सम्पूर्णं लिखित्वा अलङ्कारस्य विषयमपि लेखितव्यं। यदि छन्दसः विषयमपि लेखितव्यम्। अत्र वयं दृष्टवन्तः सर्वानां श्लोकानां किमस्ति छन्दः? अनुष्टुप् अनुष्टुप्। गतसप्ताहे वयं दृष्टवन्तः उपजातिः। उपेन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र एवमस्ति। उपजातिः तदपि लेखितव्यं परीक्षायां। So it's easy. Everything is in upajatihi. So we don't need to remember anything specific about the chandaha. We just have to remember what is the alankara. द्वितीयम् अर्थालङ्कारे द्वितीयः प्रभेदः अस्ति रूपकम्। पठतु रुक्मिणी महोदय। रूपकं लक्षणम् अभेदो भासते यस्मिन् उपमानोपमेययोः। सो यत्र उपमेययोः अभेदः वर्ण्यते तत्र रूपकालङ्कारः। रूपके रूपकवाचकं सर्वदा न दृश्यते, कदापि एव साक्षात्
एतादृशानि पदानि रूपकवाचकत्वेन भवन्ति द्वितीयवाक्यस्य अर्थः कः? तत् यत्र उपमान उपमेययोः अभेदः नो डिफरेन्स् तदेव उपमेयम् एव उपमानः इत्युक्ते रूपकालङ्कारः। तत्र रूपकालङ्कारः अस्ति। उदाहरणं पश्यतु। अयं राजा साक्षात् परमेश्वरः। उपमेयः कः? साक्षात् परमेश्वरः इत्युक्ते भेदः नास्ति। परमेश्वर राज्ञयोः भेदः नास्ति इति साक्षात् इति पदेन दृश्यते। सो तत्र अलङ्कारः रूपकम् इति उच्यते। उपमेयः कः अत्र? उपमेयः राजा परमेश्वरः उपमानम्। साक्षात् इति पदं अभेदः और भेदः सूचयति। सत्यं. So just like we saw upama vachakam in upama, it's called rupaka vachakam. So सर्वदा रूपकवाचकं न दृश्यते। यदि दृश्यते चेत् साधारणतया एव साक्षात् एतादृशां पदानां द्वारा दृश्यते। So it's not necessary that we will see these, but if we see them, typically it is eva, sakshat, ityadi. अत्र राजा परमेश्वरः इत्यनयोः भेदः एव नास्ति. So the king is Ishvara himself, Shiva himself. इत्यर्थः. अग्रे. उदाहरणम् इयं मम गृहस्य लक्ष्मीः। तत्र इयं इति उपमेयः, लक्ष्मीः उपमानं। तत्र साधारणधर्मः अपि नास्ति, रूपकवाचकम् अपि नास्ति। परन्तु मम गृहस्य लक्ष्मीः इत्युक्ते एव इति स्वीकरणीयम्। सत्यम्. अयं पत्नी अवगतं वा सर्वैः? अत्रापि इयं लक्ष्मीः, अत्रापि इयं लक्ष्मीः इत्यनयोः भेदः नास्ति। अवगतं महोदय? सुधा महोदय पठतु। रूपकालङ्कारः अन्य उदाहरणानि। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः। सुभाषितमस्ति महोदय। वयं दृष्टवन्तः। सत्यम्। आं महोदय। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः। So sakshat is the rupaka vachakam. Pashuhu is the upamanam. Now upameyam is the sahitya sangeeta kala vihinaha. सत्यम्. उपमेयः एतत् पदमस्ति। उपमेयः यस्य एतत् सर्वं विहीनमस्ति सः अत्र विहीनः, सः उपमेयः। पशुः उपमानं, साक्षात् इति रूपकवाचकम्।
अर्थम् अवगतं किल? आं महोदय। राजश्री महोदय। प्रजानां विनयाधानाद्रक्षणाद् भरणादपि प्रजानां विनयाधानाद् रक्षणाद् भरणादपि रक्षणाद् आभरणादपि स पिता पितरस्तासां केवलं जन्म हेतवः। एतदपि रघुवंशात् अस्ति। रघोः क्षम्यतां, दिलीपस्य वर्णनम् अस्ति एतत्। यथा पिता बाल्यानां कृते सर्वं करोति, तेषां कृते सः हेतुः अस्ति। यथा पिता एवमस्ति, तादृशम् एव दिलीपः अपि प्रजानां कृते, नागरिकानां कृते पिता इव अस्ति। So he is literally the father. So he takes care of all of the needs of the people. Ityartha atra. So that's what he is trying to convey. So atra upameyah kaha? उपमेयः प्रजा न Kasya prasangah asti atra? दिलीपस्य। दिलीपः एव पिता अस्ति। सो अच्छा, दिलीपः एव पिता। अस्तु। उपमानं पिता। सो उपमेयः सः अथवा दिलीपः, उपमानं पिता अस्ति। सो ही इज साक्षात् पिता, he is literally the father. So just like a father takes care of all the needs of his children, he takes care of the needs of his citizens इति उच्यते अत्र श्लोके। रुक्मिणी महोदय। चतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अपाललोचनः शम्भुः भगवान् बादरायणः। एतदपि वयं दृष्टवन्तः इतः पूर्वं। व्यासः। ओके। सो बादरायणः बादरायणः इति उपमेयः। ब्रह्मा हरिः शम्भुः एतानि पदानि उपमानानि उपमानानि, परन्तु कविः उक्तवान् सः ब्रह्मा एव, परन्तु चतुर्वदनः न, तस्य चतुर्वदनानि न सन्ति। And then स एव हरिः, परन्तु द्विबाहुः सः न। And then सः शम्भुरेव, परन्तु तस्य फाले लोचनः नास्ति, लोचनं नास्ति। महोदय, द्विबाहुरपरो हरिः। So he has two arms, but he is Hari. Because Hari has four arms, right? Four arms. He does not have four faces, but he is still Brahma. He has only two arms, but he is still Vishnu. His forehead doesn't have any eye, but he is still Shambhu. So that type of person is that he is Sakshat Vyasaha. So Vyasa is not compared. Vyasa
is himself Brahma, Vishnu and Shiva. Sakshat asti Brahma, Vishnu, Shiva. So Trimurti-रूप इव एव अस्ति Eva. एव Eva. न एव अस्तु अभ्यासं कुर्मः। राजश्री तस्याः करकिसलयः कोमलः अ, अ, करकिसलयः करः उपमेयः करः करकिसलयः किसलयम् इत्युक्ते किसलयः इत्युक्ते न जानामि महोदय कोऽपि स्मरति वा? टेंडर शूट Tender महोदय, shoots. Tender some- shoots. टेंडर शूट्स संस्कृते सस्य सस्यं सस्यम् अङ्कुरम् अङ्कुरः वल्लरी वल्लरी अपि अस्ति वा? अहं न जानामि वल्लरी इत्यस्य अर्थः कः। वल्लरी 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 इत्युक्ते लता इति अहं चिन्तितवान्। आं महोदय, वल्लरी वल्लरी इत्युक्ते लता एव। आम् किसलयः इत्युक्ते सस्यं। किसलयः किसलयः किसलयं पदद्वयमपि अस्ति। अङ्कुरमपि अस्ति। अस्तु अग्रे वदतु राजश्री महोदय। उपमेयः करः सत्यम्। उपमानः किसलयः उपमानं किसलयः। उपमानं किसलयः रूपकवाचकं कोमलत्वं न रूपकवाचकम् इत्युक्ते उपमावाचकं। सो इट् शुड् बि समथिंग लाइक एव साक्षात् इत्यादि। ओ अच्छा तद् नास्ति तत्र नास्ति, सर्वत्र सर्वदा भवेत् इत्यपि नास्ति। सो करः एव किसलयः। ओ अच्छा So we are not identifying all four components because they don't necessarily exist. But here the point to take is the hand itself is a kisalaya. That's what it is trying to convey. So एतत् एतानि त्रीणि लेखितव्यं वा? एव किसलयः I mean सत्यं। सो अत्र सत्यं एवं लेखितव्यं। करकिसलयः अत्र समासः अस्ति वा? करकिसलयः करः किसलयः आम् समासः अस्ति। कीदृशः समासः? विग्रहवाक्यं। करः एव किसलयः इत्युक्ते सादा एव उपमान उत्तरपदकर्मधारय। उपमानं वा? सो दिस् इस् अ रूपकालङ्कार। अवधारणा एव when does एव come? करेक्ट अवधारणा पूर्वपदकर्मधारय। पूर्वपदकर्मधारयः। सो अत्र यदि वयं साधारणधर्मं किम् इति वक्तुम् इच्छामः चेत् अवधारणा पूर्वपद उत्तरपद तत्र किसलयः इति उत्तरपदमस्ति। अवधारणा did we see अवधारणा उत्तरपद? No न महोदय, इट्स् ಮುಂದೆ ಅವಧಾರಣ ಪೂರ್ವಪದ
No, but what I'm saying is, but the Uttarapade eva the avadharanam asti, na? विशेषणं विशेषयेन समस्यते विशेषणं विद्या एव धनं करः एव किसलयः No, okay. So the upamanam Uttarapade asti, even avadharanam. करः एव किसलयः रुक्मिणी महोदय भवती प्रयत्नं करोतु न श्रूयते म्यूट् मध्ये अस्ति भवती अहं वचनकुसुमैः अर्चयामि वचनकुसुमैः इति उपमान उपमेयौ स्तः तत्र वचनम् एव कुसुमं तैः so तद् it's like a avadharana पूर्वपदकर्मधारय अपि बट् रूपकालङ्कारः वचनम् एव कुसुमं तैः उपमेयः उपमानं किम् ओके वचनं कुसुमम् इति उपमानं वचनम् इति उपमेयं साधारणधर्मः and रूपकवाचकम् अपि तत्र नास्ति न आवश्यकम् अपि साधारणधर्मः किं भवेत् तत्र I think सौन्दर्यं सुरभिः सौरभ्यं मृदुत्वं मृदुत्वं तदापि बहूनि लक्षणानि वक्तुं शक्नुमः सत्यं तो महोदय रूपालङ्कारः इत्युक्ते सर्वदा अवधारणा पूर्वपदसमास एव भवति वा साधारणतया एवमेव यदि समासः भवति चेत् if there is a samasa then here there is no samasa right Badarayana is compared to Brahma is equated to Brahma Vishnu and Shiva but there is no samasa here but if there is a samasa it typically from what I have seen it is avadharana purvapada karmadharaya satyam महोदय पुस्तके भवान् दत्तवान् एकम् उदाहरणं यं मम गृहे स लक्ष्मीः तत्र समासः नास्ति सो द्वे पदौ स्तः तत्र सत्यं we could also have said yam mama grihalakshmi if you say Lakshmi then tatra then it will be समस्तपदमस्ति गृहस्य न इयं मम गृहलक्ष्मीः इत्युक्ते गृहस्य लक्ष्मी but we are not joining the upameya and upamanam so when upameya and upamanam form a samastapadam then it will be avadharana karmadharaya गृहस्य लक्ष्मीः इत्युक्ते षष्ठी तत्पुरुषः षष्ठी तत्पुरुषसमासः परन्तु उपमान उपमेय पदयोः समासः भवति चेत् इट विल बी अवधारणा from what I have seen maybe there will be other examples where it's not true from what I have seen that is what I have seen Sudha Mahoday विद्याधनं सर्वधनप्रधानं so विद्याधनं so विद्या एव धनं विद्या एव धनं so here vidya is dhanam is upamanam vidya is upameyam
अपमेयः उपमेयः, सारी, क्षम्यतां महोदय। विद्या एव धनं। विद्या एव धनं, सत्यम्। आं महोदय। राजश्री महोदय। प्रजा एव मम देवताः। कः वदति एवं रीत्या? राजकीयनायकः। प्रजाः एव मम देवताः। रामः वा? रघुवंशं? No. I don't think it's in Raghuvamsha. This is just one example that Soumya Mahodaya gave. So, almost all the, no, not almost, at least half the examples I took from her course, and the others are from the Kovida Pustakam. This is from her course. प्रजाः एव मम देवताः. This is what typically a politician would say before an election, right? महोदय. द्वापरयुगे नृपाः अपि उक्तवन्तः तत्र। प्रजा उपमेयः, प्रजाः उपमानं देवताः, प्रजाः एव देवताः, रूपक अलङ्कारः। रूपकवाचकम् अस्ति वा अत्र? एव रूपकवाचकम् एव. I should write that. Minimum. गोकर्णक्षेत्रं भूकैलासः. ओके, गोकर्णक्षेत्रम् इति उपमेयः भूकैलासः उपमानं रूपकवाचकम् अपि रूपकवाचकं नास्ति, साधारणधर्मः अपि नास्ति, परन्तु रूपकालङ्कारः। सुधा महोदय। अहं देवस्य पादाम्बुजं नमामि. सो अहं देवस्य पाद अम्बुजं, पादौ एव अम्बुजे, पादौ एव अम्बुजे. पादौ इस् उपमेयः, अम्बुज इस् उपमानम्. सत्यम्. राजश्री महोदय। रामस्य मुखचन्द्रं दृष्ट्वा प्रजाः सन्तुष्टाः। उपमेयः मुखं, उपमानं चन्द्रः, मुखम् एव चन्द्रः। सत्यं, मुखमेव चन्द्रः। एकक्षणम्। गमनिका अपि पठतु कृपया। यत्र रूपके समस्तपदम् अस्ति तत्र साधारणतया अवधारणापूर्वपदकर्मधारयः। उदाहरणं करकिसलयः, वचनकुसुमं, विद्याधनम्। अवगतम्? आं महोदय। अस्तु, तृतीयः प्रभेदः अस्ति अतिशयोक्तिः। सुधा महोदय कृपया पठतु।
अर्थालङ्कारः अतिशयोक्तिः अतिशयोक्तिः लक्षणं विषयस्य अनुपादानात् विषयी उपनिबध्यते ओ यत्र उपमेयम् अनुक्त्वा केवलेन उपमानेन वर्णनं क्रियते सा अतिशयोक्तिः अवगतम्? प्रसङ्ग यत्र उपमेयम् अनुक्त्वा वितौट् उपमेयं केवलेन उपमानेन वर्णनं क्रियते सा अतिशयोक्तिः। आं महोदय। उपमानं तुलना न क्रियते, उपमानम् उपमेयस्य तुलना न भवति। न भवति भवति परन्तु आ, उपमेयम् अनुक्त्वा उपमानम् उपमेयः न दृश्यते। वाक्ये वयम् उपमेयस्य न वदामः, उपमेयं किम् इति न वदामः एव। So we don't utter what the upameya is. वर्णनात् अहं ज्ञातव्यम्। उपमानस्य वर्णनात्, from that varnanam we have to find out what the upameyam is. Is it so, Mahodaya? We don't have to find out. So उदाहरणं पश्यामः। अहो सिंहः आगच्छति। So अत्र उपमेयः अस्ति वा? So चिन्तयतु, यदि कोऽपि वीरः अस्ति, सः आगच्छति, तस्य विषये कोऽपि वदति अहो सिंहः आगच्छति। So they are not saying सः सिंहः आगच्छति अथवा दिलीपः सिंहः आगच्छति, एवं न। They are just saying सिंहः आगच्छति। परन्तु is a lion really coming? No, they are talking about some human being who has the qualities of a simha. So उपमेयं न अनुक्त्वा, उपमेयं न दृश्यते, तस्य उच्चारणं न कुर्मः, केवलम् उपमानेन। उपमानम् अत्र किमस्ति? सिंहः। उपमानेन वर्णनं क्रियते। सो सम वीरः, तस्य वर्णनं सिंहेन क्रियते, परन्तु सः कः इति न उच्यते। So that is called अतिशयोक्ति। एतद् वाक्यमपि पठतु। प्रसङ्गात् एव कस्य विषये उच्यते इति ज्ञायते। From the सन्दर्भं। So अत्र सिंहः आगच्छति, कस्य विषये एतत् अस्ति वयं न जानामि। So we need to know more context. Who is that Veera about whom we are talking about, and who is equated to a Simha? उपमेयः कोऽपि वीरः, उपमानं सिंहः। So this is not given, so this is implied. आं महोदय। अत्र कमपि वीरं सूचयितुं तस्य सिंहेन सह तुलना क्रियते अथवा तं सिंहः इति उच्यते। अवगतम्? आं महोदय। द्वितीयम् उदाहरणमपि पठतु। भाग्यं मम परमेश्वरः समागतः। ओके, परमेश्वरः समागतः। भाग्यं मम परमेश्वरः समागतः। परमेश्वरः इज द उपमानम्। उपमेयं some person who is equated to God. भगवान् एव आगच्छति, परन्तु साक्षात् भगवान् आगच्छति वा? न। कोऽपि श्रेष्ठः व्यक्तिः अस्ति,
श्रेष्ठव्यक्तिः अस्ति, श्रेष्ठपुरुषः अस्ति, सः आगच्छति चेत् वदामः परमेश्वरः एव आगच्छति इति। उपमेयः कोऽपि श्रेष्ठः पुरुषः, उपमानं परमेश्वरः। अत्र कोऽपि श्रेष्ठः पुरुषः अस्ति, तम् उद्दिश्य परमेश्वरः इति उच्यते। अवगतम्? आं महोदय। सर्वैः अवगतं वा? अस्तु, राजश्री महोदय। अस्य नीलोत्पलद्वन्द्वात् निस्सरन्ति शिताः शराः। नीलोत्पलद्वन्द्वात् निस्सरन्ति शिताः निस्सरन्ति इत्युक्ते किम्? निस्सरन्ति निर्गच्छति निर्गच्छन्ति। किं निर्गच्छन्ति? शराः कीदृशाः शराः? शिताः इत्युक्ते शार्प्। शार्प् अस्तु। शिताः शराः निर्गच्छन्ति। कस्मात् निर्गच्छन्ति? नीलोत्पलद्वन्द्वात्। ओ अस्तु, इट् इस् दि ऐस्। कापि स्त्री अस्ति, तस्य नेत्रे नीलोत्पले इव स्तः। तां कोऽपि कुपितवान् अतः सा नेत्रे नेत्रयोः नेत्राभ्यां शराः निस्सरन्ति. So this is a very common usage in our languages also, right? She was shooting arrows through her eyes. Iti vadamah kila. It's a very common usage. तो नीलोत्पल इत्युक्ते जानाति वा? अम्बुजं। नीलाम्बुजं। नीलाम्बुज। नीलोत्पले उपमानं न शिताः शराः। This whole thing, there are two atishayokti here. So Nilotpala Dvandvam itself, so we are not saying eyes explicitly. The arrows are coming from two blue lotuses. So are we saying eyes here? No. It is implied. So Nilotpala Dvandvaha iti upamana. Upameyah netre iti asti. नेत्रे उपमेयः नीलोत्पलद्वन्द्वः उपमानः। उपमानम्। शिताः शराः। Sharaha. So are there literally arrows coming from her eyes? Nasti. So her kataksham iti vadamah kila. So her drushti, whatever is coming from her eyes, that is like sharaha. So there are no so it's not saying what is coming, but they are being compared to whatever is coming from her eyes are being compared to arrows. So upamanam asti, upameyah nasti. Avagatam? अत्र अतिशयोक्तिद्वयमस्ति.
अत्रापि नीलोत्पलद्वन्द्व इत्यत्रापि उपमेयः नास्ति। अक्षु इति अध्याहृतमस्ति। अत्रापि शराः शिताः शराः इति उपमानमस्ति। बट what literally is the दृष्टि, that gaze, that is अध्याहृतम्. So there is no उपमेयः अत्रापि, केवलम् उपमानम् अस्ति। अस्तु अस्तु महोदय। बहु सुन्दरं वाक्यम् अस्ति। आं महोदय। रुक्मिणी महोदय। स्थाने कल्पतरुर्जातः काकतीय महादधेः महादधेः anyway, और महोदधेः महादधेः। काकतीय साम्राज्यं जानाति किल? काकतीय अस्ति रामस्य वंशः? No. It's in भारतस्य no. सुधा महोदय जानाति? सुधा वरंगल महोदय। The present day Telangana. So there used to be a Vamsha called Kakatiya Vamsha. They ruled from around 11th century to 13th or 14th century. So it's a very famous Vamsha. They were rulers for Warangal and surrounding areas of today. So this is taken from some shloka. Kalpataruhu jataha. So Kalpataruhu काकतीय इति अहं किञ्चित् सन्दर्भं दास्यामि। प्रथमं कल्पतरुः जातः। कल्पतरुः is born. जातः is born. काकतीय महादधे। दधि इत्युक्ते महादधि। समुद्रम। न आदधि और उदधि? उदधि आदधि अपि समुद्र इत्यर्थः। महादधि समुद्रम। Okay. So from the Kakatiya Mahasamudram, a Kalpataru is born. So अत्र प्रथमं नीलवर्णे पदं यत्किमपि अस्ति तद् कीदृशं पदम् अस्ति इति वदतु। कल्पतरु इत्युक्ते पारिजातः इत्यर्थः। सो तत्र प्रसङ्ग ऊहनीयं कल्पतरुः विश् फुल्फिल्लिङ्ग् ट्री। कल्पतरु इव एकः नृपः तस्य जननम् अभवत्। परन्तु साक्षात् कल्पतरुः जन्मम् अभवत्। It's also अतिशयोक्ति। अतिशयोक्ति। So प्रतापरुद्रः इति न उक्तं। So अत्र प्रतापरुद्रः इति नाम्ना एकः राजा अस्ति। सः काकतीयवंशस्य प्रसिद्धः राजा प्रतापरुद्रः। तस्य विषये अस्ति। सो प्रतापरुद्रः इति न दृश्यते, परन्तु तं कल्पतरुः इति कथ्यते अत्र। सो अतिशयोक्ति सत्यम्। अत्र काकतीय महादधेः कीदृशं पदमस्ति? काकतीय
इति महादधिः तस् तस् तस्मिन् और तस्मात् तस्मिन् But we'll come to the samasa in a minute. Is this some kind of alankara? तदपि अतिशयोक् no that is काकतीय इति महादधेः. Okay, I keep thinking of samasa. See, महादधिः उपमानम् उपमेयं द्वे अपि दत्ततः तत्र उपमेयः कः? उपमेयः काकतीयवंशः. उपमानम् उपमानं महादधिः. तत्र समानत्वम् अस्ति वा नो चेत् न अभेदः अभेदः अस्ति. अस्ति. So that is the second रूपकालङ्कारः. रूपकालङ्कारः सत्यं. काकतीयवंशः एव महादधिः. So the प्रथमपदस्य अलङ्कारः अतिशयोक्तिः. सत्यम्. अत्र कल्पतरुः इति अतिशयोक्तिः. सत्यम्. Okay. द्वितीयपदम् ओके रूपकम् अस्ति. उत्तमम्. महोदय वदतु. अतिशयोक्ति अत्र कल्पतरुः इति अतिशयोक्तिः. no, what I'm trying to say is actually it is similar to Rupakam. The only difference is Upameyah nasti. सत्यं. यत्र उपमेयः न दृश्यते. So that is अतिशयोक्तिः. सत्यं. So it is actually talking about this king called Prataparudraha. He is equated to Kalpataru, but it is not saying who explicitly. It is implied that it's talking about Prataparudraha. So Prataparudra himself is Kalpataru, but it's not saying Prataparudra. So उपमेयः न उच्यते. केवलम् उपमानेन वर्णनं तुलना अस्ति. अतः अतिशयोक्तिः. अवगतम्? महोदय. तो यत्र उपमेयः अस्ति तत्र it becomes रूपकम्. Not just that. It has to भेदः नास्ति. भेदः न भवितव्यम्. काकतीय महादधे उपमानः अस्ति. If suppose काकतीय नास्ति चेत् only महादधे, then that will become a अतिशयोक्ति. सत्यं. But what I'm trying to say is just because there is a lack of upameyah, it doesn't automatically make it a atishayokti. Or the presence of upameya doesn't automatically make it a rupakam. So remember, in a luptopama, upameya can be missing. We have seen one udaharana also. लुप्तोपमा अपि भवितुम् अर्हति. अहो कर्णसदृशः दानशीलः. उपमेयः नास्ति अत्र. So we can't say this is atishayokti because it says sadrushah. अहो कर्णः गृहमपि दानं कृतवान् इति वाक्यमस्ति. चिन्तयतु. कोऽपि दानशीलः अस्ति, तम् उद्दिश्य अहं वदामि अहो कर्णः तस्य गृहमपि दानं कृतवान् इति. Then it becomes अतिशयोक्ति because we are not
saying who that Danashila is. We are just saying Karna has donated his house. So we are saying he is equated to, that Danashila is equated to Karna. अस्तु Avagatam? आं महोदय अस्तु, अहं चिन्तितवान् अभ्यासमपि कुर्मः इति, परन्तु समयः अभवत्। अग्रिमसप्ताहे कुर्मः। अतिशयोक्ति, one अभ्यास remains, चिन्ता नास्ति। अस्तु, प्रश्नाः सन्देहाः सन्ति वा? अस्तु, अग्रिमसप्ताहे विषयद्वयम् अवशिष्यते, तदपि कृत्वा अलङ्कारस्य विषयं समापयामः। किम् अवशिष्यते? श्लेषः, तदनन्तरम् अर्थन्यासः, अर्थान्तरन्यासः, श्लेषः अवशिष्यते। अतिशयोक्तौ अभ्यासम् अपि अवशिष्यते। एतत् कृत्वा अलङ्कारस्य विषयम् अग्रिमसप्ताहे समापयामः। अस्तु, सुधा महोदय कृपया मङ्गलश्लोकं करोतु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। Stop recording.